एव शक्त्या युक्तो यदि भवति शक्तः प्रभवितुम् न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वाम् आराध्या हरिहर विरिञ्चादिभिरपि प्रणतुम् स्तोतुम् वा कथमकृत् पुण्यः प्रभवति अविद्यानां अन्तःस्थिमिर मिहिर द्वीपनगरी जडानां चैतन्य स्तबक मकरन्द श्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपु वराहस्य भवति प्रकटित वराभीत्य भिनया भयात्रातुं दातुं फलमपि च वाञ्छा समधिकं
शरण्ये लोकानां तव हि चरणावेव निपुणम्। स्थितं
स्वाधिष्ठानि हृदि मरुत माकाशमुपरि मनोपि ब्रूमध्ये सकलमपि भित्वा कुलपथं सहस्रारि पद्मे सह रहसि पत्या विहरसि चतुर्भिः श्रीकंठे शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोः नवभिरपि मूल प्रकृतिभिः चतुश्चत्वारिंशत् वसुधरतराश्र त्रिवलय त्रिरेखाभिः सार्धं तव चरणकोणा परिणता त्वदीयं सौन्दर्यं तुहिन गिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा लोकौ सुख्यात् अमरललना यान्ति मनसा तपोभिः दुष्प्रापामपि गिरिश सायुज्य पदवी कवीन्द्राणां चेत कमल वनपालातक रुचिं भजन्ति हि सन्तः
कतिचित् अरुणा मेव भवति। विरिञ्चि प्रियस्य तरुणतर शृंगार लहरी गभीराभिः वाग्भिः विदधति सतां रंजन ममी। सवित्रीभिर्वाचा शशिमणि शीलाभंग रुचिभिः वशिन्या द्याति त्वां सह जननी संचिन्तयति यः सकर्ता काव्यानां भवति महता रुचिभिः। वचोभिः वाग्देवी वदन कमला मोद मधुरै मुखं बिन्दुं कृत्वा उचयुगं अधस्तस्य तदधो हरार्धं ध्यायेद्यो परमहिषी ते मन्मथ कला। ससत्यः संशोभं नयति वनिता इत्यति लघु त्रिलोकीमप्याशु भ्रमयति रविन्दु स्तनयुगा। शिव शक्तिः कामः
శితి రథ రవి శీత కిరణ స్మరో హంసశ్చక్ర తదను చ పరామార హరయః అమీర్లేఖాభిః తిసృభిః అవసానేషు ఘటితాః భజంతే వర్ణాస్తే తవ జనని Thank you.
कृते माणिक्यत्वं गगन मणिभिः सान्द्रघटितम्। किरीटन्ते हिमगिरिसुते कीर्तयति सनीडे यच्छायाच रणशबलं चंद्रशकरं धनु शौनं सीरं किमिति न निपद्नाति धीषणं। भ्रुवो भुग्नि किंचित् भुवन भयभंग व्यसनी त्वदी नेत्राभ्या मधुकर रुचिभ्यां धृतगुणं धनुर्मन्ये सवितरकर गृहीतं रतिपते प्रकोष्ठे
मुष्टौ च स्थगयति निगूढान्तरमुमे सूते सव्यं तव नयनं अर्कात्मकतया प्रियामा वामन्ते सृजति रजनी द्वितीयाते दृष्टिः दरदलित हेमाम्भुजरुचिः समाधत्ते दिवसनिशयोः अन्तरचरी कर्णयुगलम्
स्वाद तरलौ असूया संसर्गात अलिकनयनं किंचि दरुणं शिवे शृङ्गारार्द्रा ततितरजने उत्सनपरा सरोषा गङ्गायां गिरिशा चरिते विस्मयवती हराहिभ्यो भीता सरसिरुह सौभाग जननी खीषु स्मीराते मयि जननि दृष्टिः सकरुणा गते कर्णाभ्यर्णं गरुतं इव पक्ष्माणि दधति पुरां भेत्तुः चित्त प्रशमरस वित्रावण हरे इमे नेत्रे गोत्राधरपति कुलोत्तं सकलिके कर्णाकृष्ट स्मरशर विलासं कलयतः विभक्त त्रैवर्ण्यं व्यतिकरित लीलांजन तया विभाति
त्वन्नेत्र त्रितयमिदं ईशान दैते पुनः स्रष्टु देवा त्रुहिणा हरिरुद्रा उपरता रज सत्वं बिभ्रत्तम इति गुणानां त्रयमिव पशुपति पराधीन हृदये दयामित्रैर्नेत्रैः अरुणं धवल श्याम रुचिभिः जगदिदं अशेषं
प्रलयतः परित्रातुं शङ्के परिहृत निमेषास्तव दृशः रसं त्वत् भजनवान्।